वेदांशः येन प्रजा भूतमयी सम्भवकर्दम हेमाशय मे कुले मातरं पद्ममालिनीम् आत्सृजन्तु स्निग्धानि चिक्लीतवसमे गृहे श्रीं मातरं हेमाशय मे कुले आद्राम्यर्णीं पुष्टिं इङ्गलां हेन्दमालिनीं चन्द्रां प्रभंगीं लक्ष्मीं यशवेदम आवह कर्णीं लक्ष्मीं हिङ्गुणां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह जातवेदो लक्ष्मीर्मन्त्रगामिनीं हिरण्यां हिरण्यं विन्देयं दास्योश्वान् विन्देयं पुरुषानहं महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। विश्वाक्षं विश्वशम्भवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषद्विश्वमुपजीवति हरिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणमहात्मे भाष्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरो तत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिस्तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भवं न कोशप्रतीकाशं हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्यान्तेनाभ्य उपरि तिष्ठति पद्ममालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं शिलाभिस्तुलं भक्त्या कोशसन्निभम् अस्यान्ते सुशिरगं तस्मिन् कृष्णं प्रवर्तितम् वह्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभग्विभवन्तिष्ठन्नाहारमजरः कविः स्त्रियगूर्ध्वमधश्चाये तस्मैस्तस्य सन्ततः तन्देति माता मातादतलमस्तकः अग्रमध्यान्यकाणियोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेकैव भास्वरात् नीवारशोकमत्तन्वी पीतावास्यत्यणूपमा अस्यां व्यवस्थितः स ब्रह्म सह ऋषिवसेन्द्रसोक्ष परमस्वराट् ॐ सत्यं परं ब्रह्म सदृशं कृष्णपिङ्गळम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वायुपुत्राय धीमहि तन्नो विष्णुप्रचोदयात् ये च विद्महे विष्णुपत्नी च धीमहि तन्नो प्रचोदयात्। गोविंद गोविंद आंजनेय स्वामी पादारवे गति गोविंद गोविंद।